ॐ नमः शिवाय। अथ तृतीयोऽध्याय। व्यासुवाच इत्याकर्णवचः श्रोतं प्रोचुस्ते परमर्षयः। वेदान्तसार सर्वस्वं पुराणं श्रावयाद्भुतम्। इति श्रुत्वा मुनीनां सवचनं सुप्रहर्षितः संस्मरन् शङ्करं सूतः प्रोवाच मुनिसत्तमान्। सूतुवाच शृण्वन्तु ऋषयः सर्वे स्मृता शिवमनामयं पुराणप्रवणं शैवं पुराणं वेदसारजम्। यत्र गीतं त्रिकं प्रीत्या भक्तिज्ञानविरागकं वेदान्तवेद्यं सदस्तु विशेषेण प्रवर्णितं। शृण्वन्तु ऋषयः सर्वे पुराणं वेदसारजम्। पुराकालेन महता कल्पे अतीते पुनः पुनः अस्मिन्नुपस्थिते कल्पे प्रवृत्ते सृष्टिकर्मणि मुनीनां षट्कुलीनानां ब्रुवतामितरेतरम्। इदं परमिदं नेति विवादः महान् भूत्। ते अभिजग्मुर्विधातारं ब्रह्माणं प्रष्टुमव्ययं। वाग्भिर्विनयगर्भाभिः सर्वे प्राञ्जलयो अब्रुवन्। त्वं हि सर्वजगद्धाता सर्वकारणकारणं। कः पुमान् सर्वतत्तेभ्यः पुराणः परतः परः। ब्रह्मोवाच यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। यस्मात् सर्वमिदं ब्रह्म विष्णुरुद्रेन्द्रपूर्वकं। सह भूतेन्द्रियैः सर्वैः प्रथमं सम्प्रसूयते। एष देवो महादेवः सर्वज्ञो जगदीश्वरः। अयं तु परया भक्त्या दृश्यते नान्यथा क्वचित्। रुद्रो हरिहरश्चैव तथान्ये च सुरेश्वरा। भक्त्या परमया तस्य नित्यं दर्शनकाङ्क्षिणः। बहुनात्र किमुक्तेन शिवे भक्त्या विमुच्यते। प्रसादाद्देवता भक्तिः प्रसादो भक्तिसम्भवा। यथेऽहङ्काररतो बीजं बीजतो वा यथाङ्कुरः। तस्मादीश प्रसादार्थं यूयं गत्वा भुवं द्विजाः। दीर्घसत्रं समाकृतं यूयं वर्षसहस्रकम्। माध्वरेशस्य शिवस्यैव प्रसादतः। वेदोक्तविद्यासारं तु ज्ञायते साध्यसाधनम्। मुनय ऊचुः अथ किं परमं साध्यं किं वा तत्साधनं परं। साधकः कीदृशस्तत्र तदिदं ब्रूहि तत्त्वतः। ब्रह्मोवाच साध्यं शिवपदप्राप्तिः साधनं तस्य सेवनं। साधकस्तत्प्रसादाद्यो नित्यादिफलनिःस्पृहः। कर्म कृत्वा तु वेदोक्तं तदर्पितमहाफलं। परमेशपदप्राप्तिः शालोक्यादिक्रमात् ततः। तत्तद्भक्त्यनुसारेण सर्वेषां परमं फलं। तत्साधनं बहुविधं साक्षादीशेन बोधितं। संक्षिप्य तत्र वः सारं साधनं प्रब्रवीम्यहम्। श्रोत्रेण श्रवणं तस्य वचसा कीर्तनं तथा मनसा मननं तस्य महासाधनमुच्यते। श्रोतव्यः कीर्तव्यश्च
मन्तव्यश्च महेश्वरः इति श्रुतिप्रमाणं नः साधनेनामुना परं साध्यं व्रजतः सर्वार्थसाधनैकपरायणाः प्रत्यक्षं चक्षुषा दृष्ट्वा तत्र लोकः प्रवर्तते अप्रत्यक्षं हि सर्वत्र ज्ञात्वा श्रोत्रेण चेष्टते तस्माच्छ्रवणमेवादौ श्रुत्वा गुरुमुखात् बुधः ततः संसाधयेदन्यत् कीर्तनं मननं शुद्धि क्रमान् मननपर्यन्ते साधने अस्मिन् सुसाधिते शिवयोगो भवेत्तेन सालोक्यादिक्रमाच्छनै सर्वाङ्गव्याधयः पश्चात् सर्वानन्दश्च लीयते अभ्यासात् क्लेशमेतद्वै पश्चाद्यान्तमङ्गलम् इति श्री शिव महापुराणे प्रथमायां विद्वेषसंहितायां साध्यसाधन विचारं नाम तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। मुने ऊचुः मननं कीदृशं ब्रह्मञ्च श्रवणं चापि कीदृशं कीर्तनं वा कथं तस्य कीर्तयैतत्तथायथं ब्रह्मोवाच पूजा जपेश गुणरूपविलासनाम्नां युक्तिप्रियेण मनसा परिशोधनं यत् तत्सन्ततं मननमीश्वरदृष्टिलभ्यं सर्वेषु साधनवरेष्वपि मुख्यं गीतात्मना श्रुतिपदेन च भाषया वा शम्भुप्रतापगुणरूपविलास नाम्नां वाचा स्फुटं तु रसवतं स्तवनं यदस्य तत्कीर्तनं भवति साधनमत्र मध्यं येनापि केन करणेन च संसप्तपुञ्जं यत्र क्वचित् शिवपरं श्रवणेन्द्रियेण स्त्रीकेलिवत् दृढतरं प्रणिधीयते यत् तद्वै बुधा श्रवणमत्र जगत्प्रसिद्धं सत्सङ्गमेन भवति श्रवणं पुरस्तात् संकीर्तनं पशुपतेरथ तत्तृणं स्यात् सर्वोत्तमं भवति तन्मनं तदन्ते सर्वं हि सम्भवति शङ्करदष्टिपाते। सूतुवाच अस्मिन् साधनमाहात्म्ये पुरावृत्तं मुनीश्वर युष्मदर्थं प्रवक्ष्यामि शृणुध्वमवधानतः पुरा मम गुरुर्व्यासः पराशरमुनिसुतः तपश्चार सम्भ्रान्तः सरस्वत्यास्तटे शुभे गच्छन् यदृच्छया तत्र विमानेनार्करोचिषा सनत्कुमारो भगवान् ददर्शं मम देशिकं ध्यानारूढः प्रबुद्धो असौ ददर्श तमजात्मजं प्राणिप्रत्याह सम्भ्रान्तः परं कौतूहलं मुनिः दत्त्वार्घ्यमस्मै प्रददौ देवयोग्यं च विष्टरं प्रसन्नः प्राह तं प्रभवं प्रभुर्गम्भीरया गिरा। सनत्कुमार उवाच सत्यं वस्तु मुने दद्या साक्षात्करणगोचरः सशिवो अथ सहायो अत्र तपश्चरसि किं कृते एवमुक्तः कुमारेण प्रोवाच स्वयं मुनिः धर्मार्थकाममोक्षाश्च वेदमार्गे कृतादरा बहुधा स्थापिता लोके मया तत्कृपया तथा एवं भूतस्य मेऽप्यमेवं गुरुभूतस्य सर्वतः मुक्तिसाधनकं ज्ञानं नादेति परमाद्भुतं
तपश्चरामि मुक्त्यर्थं न जाने तत्र कारणम्। इत्थं कुमारो भगवान् व्यासेन मुनिनार्थितः। समर्थः प्राह विप्रेन्द्राश्चयं मुक्तिकारणम्। श्रवणं कीर्तनं शम्भोर्मननं च महत्तरम्। त्रयं साधनमुक्तं मुक्तं च विद्यते वेदसम्मतम्। पुराहमथ सम्भ्रान्तो ह्यन्यसाधनसम्भ्रमः। अचले मन्दरे शैले तपश्चरणमाचरम्। शिवाज्ञया ततः प्राप्तो भगवान् नन्दिकेश्वरः। स मे दयालुर्भगवान् सर्वसाक्षी गणेश्वरः। उवाच मह्यं सस्नेहं मुक्तिसाधनमुत्तमम्। श्रवणं कीर्तनं शम्भोर्मननं वेदसम्मतं। त्रिकं च साधनं मुक्ते शिवेन मम भाषितं। श्रवणादित्रिकं ब्रह्मन् कुरुष्वेसि मुहुर्मुहुः। एवमुक्त्वा ततो व्यासं सानुगो विधिनन्दनः। जगाम स्वाभिमानेन पदं परमशोभनम्। एवमुक्तं समासेन पूर्ववृत्तान्तमुत्तमम्। ऋषय ऊचुः श्रवणादित्रयं श्रुतमुक्त्युपायस स्वैरितः। श्रवणादित्रिके अशक्तः किं कृत्वा मुच्यते जनः। अयत्नेनैव मुक्तिः स्यात् कर्मणा केन हेतुना। इति श्री शिवपुराणे प्रथमायां विद्वेषसंहितायां साध्यसाधनखण्डे चतुर्थोऽध्यायः। अथ पंचमोऽध्यायः। सूत उवाच श्रवणादित्रिके अशक्तो लिङ्गं वीरं च शाङ्करं संस्थाप्य नित्यमभ्यर्चितरेत् संसारसागरम्। अपि द्रव्यं वहेदेव यथा बलमवञ्चयन्। अर्पेल्लिङ्गवेरार्थमर्चयेदपि सन्ततं। मण्डपं गोपुरं तीर्थं मठं क्षेत्रं तथोत्सवम्। वस्त्रं गन्धं च माल्यं च धूपं दीपं च भक्तितः। विविधान्नं च नैवेद्यं पूपव्यञ्जनैर्युतं। छत्रं ध्वजं च व्यञ्जनं चामरं चापि सङ्गकम्। राजोपचारवत् सर्वं धारयेल्लिङ्गवेरयोः। प्रदक्षिणां नमस्कारं यथाशक्ति जपं तथा। आवाहनादिसर्गान्तं नित्यं कुर्यात् सुभक्तितः। इत्थमभ्यर्चयन् देवं लिङ्गे वीरे च शाङ्करे। सिद्धमेति शिवप्रीत्या हित्वापि श्रवणादिकं। लिङ्गवीरार्चनामात्रान् मुक्ताः पूर्वे महाजना। मुनय ऊचुः वीरमात्रे तु सर्वत्र पूज्यन्ते देवतागणा। लिङ्गे वीरे च सर्वत्र कथं सम्पूज्यते शिवः। सूत उवाच अहो मुनीश्वराः पुण्यं प्रश्नमेतन्महाद्भुतम्। अत्र वक्ता महादेवो नान्यो अस्ति पुरुषः क्वचित्। शिवेनोक्तं प्रवक्ष्यामि क्रमात् गुरुमुखात् श्रुतं। शिवैको ब्रह्मरूपत्वान्निष्कलः परिकीर्तितः। रूपित्वात् सकलस्तत्तत्तस्मात् सकलनिष्कलः। निष्कलत्वान्निराकारं लिङ्गं तस्य समागतं। सकलत्वात् तथा वीरं साकारं तस्य संगतं। सकलाकलरूपत्वात् ब्रह्मशब्दविदः परः। अपि लिङ्गे च वरे च
नित्यमभ्यर्चयते जनैः अब्रह्मत्वात्तदन्येषां निष्कलत्वं न हि क्वचित् तस्मात्ते निष्कले लिङ्गे नाराध्यन्ते सुरेश्वराः अब्रह्मत्वाच्च जीवत्वात्थान्ये देवतागणाः तूष्णीं सकलमात्रत्वादर्चयन्ते वीरमात्रके जीवत्वं शङ्करान्येषां ब्रह्मत्वं शङ्करस्य च वेदान्तसंसारसंसिद्धं प्रणवार्थे प्रकाशनात् एवमेव पुरा पृष्टो मन्दरे नन्दिकेश्वरः सनत्कुमारमुनिना ब्रह्मपुत्रेण धीमता सनत्कुमारुवाच शिवान्यदेववश्यानां सर्वेषामपि सर्वतः वीरमात्रं च पूजार्थं श्रुतं दृष्टं च भूरिशः शिवमात्रस्य पूजायां लिङ्गं वरं वीरं च दृश्यते अतस्तद्ब्रूहि कल्याणतत्त्वं मे साधुबोधनम् नन्दिकेशरुवाच अनुत्तरमिमं प्रश्नं रहस्यं ब्रह्मलक्षणं कथयामि शिवेनोक्तं भक्तियुक्तते अनग शिवस्य ब्रह्मरूपत्वान्निष्कलवाच्च निष्कलं लिङ्गं तस्यैव पूजायां सर्ववेदेषु सम्मतं तस्यैव सकलत्वाच्च तथा सकलनिष्कलं सकलं च तथा वीरं पूजायां लोकसम्मतं शिवान्येषां च जीवत्वात् सकलत्वाच्च सर्वतः वीरमात्रं च पूजायां सम्मतं वेदनिर्णये स्वाविर्भावे च देवानां सकलं रूपमेव हि शिवस्य लिङ्गं वीरं च दर्शने दृश्यते खलु सनत्कुमारुवाच उक्तं त्वया महाभागलिङ्गवीरप्रचारणं शिवस्य च तदन्येषां विभज्य परमार्थता तस्मात् तदेव परमं लिङ्गं वीरादिसम्भवं श्रोतुमिच्छामि योगीन्द्रलिङ्गाविर्भावलक्षणम् नन्दिकेशरुवाच शृणुवत्स भवत्प्रीत्या वक्ष्यामि परमार्थतः पुरा कल्पे महाकाले प्रपन्ने लोकविश्रुते अयुध्येतां महात्मानो ब्रह्मविष्णु परस्परं तयोर्मानं निराकर्तुं मध्ये परमेश्वरः निष्कलस्तम्भ रूपेण स्वरूपं समदर्शयत् ततः स्वलिङ्गचिह्नत्वात् स्तम्भतो निष्कलं शिवः स्वलिङ्गं दर्शयामास जगतां हितकाम्यया तदा प्रभृति लोकेषु निष्कलं लिङ्गमैश्वरं सकलं च तथा वैरं शिवस्यैव प्रकल्पितं शिवान्येषां तु देवानां वीरमात्रं प्रकल्पितं तत्तद्वीरं तु देवानां तद्भोगप्रदं शुभं शिवस्य लिङ्गवीरत्वं भोगमोक्षप्रदं शुभम् इति श्रीमहापुराणे प्रथमायां विदेशसंहितायां शिवलिङ्गमहिम्नवर्णनं नाम पंचमोऽध्यायः। अथ षष्ठोऽध्यायः। नन्दिकेशरुवाच पुरा कदाचिद्योगीन्द्र विष्णुर्विषधरासनः सुस्वापपरया भूत्या स्वानुगैरपि संवृतः यदृच्छया गतस्तत्र ब्रह्मविदां परः अपृच्छत् पुण्डरीकाक्षं शयानं सर्वसुन्दरं
कस्त्वं पुरुषवच्छेषे दृष्ट्वा मामपि द्रप्तवत् उत्तिष्ठ वत्स मां पश्य तव नाथमिहागतम् आगतं गुरुमाराध्यं दृष्ट्वा यो द्रप्तवच्चरेत् द्रोहिणस्तस्य मूढस्य प्रायश्चितं विधीयते इति श्रुत्वा वचः क्रुद्धो वै शान्तवदाचरन् स्वस्ति ते स्वागतं वत्स तिष्ठ पीठमितो विश किमु ते व्यग्रवद्वक्त्रं विभाति विषमेक्षणं ब्रह्मोवाच वत्स विष्णो महामानमागतं कालवेगतः पितामहश्च जगतः पाता च तव वत्सक विष्णुर्वाच मतस्तं जगदिदं वत्स मनुषे त्वं हि चेरिवत् मन्नाभिकमलाज्जातः पुत्रस्त्वं भाससे वृथा नन्दिकेशरुवाच एवं हि वदितोस्तत्र मुक्तयोर्जयोस्तथा अहमेव वरो न त्वमहं प्रभुरहं प्रभुः परस्परं हन्तु कामो चक्रतुः समरोद्यमम् युयुधाते अमरो वीरो हंसपक्षीन्द्रवाहनो वैरञ्च्या वैष्णवाश्चैव मिथो युयुधिरे तदा तव द्विमानगतयः सर्वा वै देवजायतः दिद्रच्छवः समाजग्मुः समरं तं महाद्भुतं क्षिपन्तः पुष्पवर्षाणि पश्यन्तः स्वैरमम्बरे सुपर्णवाहनस्तत्र क्रुद्धो वै ब्रह्मवक्षसि मुमोच बाणान् संघानस्तांश्च विविधान् बहून् मुमोचाथ विधिः क्रुद्धो विष्णोरुरसि दुःसहान् वाणाननलशङ्काशनस्त्रांश्च तदाश्चर्यमिति स्पष्टं तयोः समरगोचरं समीक्ष दैवतगणाः सशंशुर्भृशमाकुलाः ततो विष्णुः सुसंक्रुद्धः स्वसन्व्यसनकर्षितः माहेश्वरास्त्रं मतिमान् सन्दधे ब्रह्मणोपरि ततो ब्रह्मा भृशं क्रुद्धः कम्पयन् विश्वमेव हि अस्त्रं पाशुपतं घोरं सन्दधे विष्णुवक्षसि ततस्तदुत्थितं व्योम्नि तपनायुतसन्निभं सहस्रमुखमत्युग्रं चण्डवातभयङ्करम् अस्त्रद्वयमिदं तत्र ब्रह्मविष्णवोर्भयङ्करम् इत्थं बभूव समरं ब्रह्मविष्णवो परस्परं ततो देवगणाः सर्वे विषण्णा भृशमाकुलाः ऊचुः परस्परं तात राजक्षोभे यथा द्विजा सृष्टिः स्थितस्य संहारस्तिरोभावोऽप्यनुग्रह यस्मात् प्रवर्तते तस्मै ब्रह्मणे च त्रिशूलिने अशक्यमन्यैर्
यदनुग्रहं विना तृणच्छयो अप्यत्र यद्रक्षया क्वचित् इति देवा भयं कृत्वा विचिन्वन्तः शिवक्षयं जग्मुः कैलासशिखरं यत्रास्ते चन्द्रशेखरः द्रष्टवैवमहृष्टा पदं तत्पारमेश्वरं प्रणेमु प्रणवाकारं प्रविष्टास्तत्र सद्मनिः ते अपि तत्र सभामध्ये मण्डपे मणिविष्टरे विराजमानमुमया ददृशुर्देवपुङ्गवं सभ्योत्तरेतरपदं तदर्पितकराम्बुजं स्वगणैः सर्वतो जुष्टं सर्वलक्षणलक्षितं विद्यमानं विशेषज्ञैः स्त्रीजनैस्तीव्रभावनैः संस्यमानं सदा वेदैरनुगृह्णन्तमीश्वरं द्रष्टवैवमीश ममराः सन्तोषलिलेक्षणाः दण्डवत् दूरतो वत्स नमस्य कुर्महागणाः तान् वेक्ष्य पतिर्देवान् समीपे चाह्वयद्गणैः अथ संह्लादयन् देवान् देवो देवशिखामणिः अवोचदथ गम्भीरं वचनं मधुमङ्गलम्। इति श्री शिव महापुराणे प्रथमायां विद्वेषसंहितायां देवानां कैलासयात्रावर्णनं नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः। ईश्वरुवाच वत्सकाः स्वस्तिवः कच्चिद्वर्तते मम शासनात् जगच्च देवतावंशः स्वस्वकर्मणि किं न वा प्रागेव विदितं युद्धं ब्रह्म विष्णवोर्मयासुराः भवतामभितापेन पौनरुक्तेन भाषितम् इति संहितया माध्वा कुमारपरिभाषया समतोषयदम्बायाः पतिस्तत्सुरव्रजम्। अथ युद्धाङ्गणं गन्तुं हरिधात्रोरधीश्वरः आज्ञापयद्गणेशानां शतं तत्रैव संसदि। ततो वाद्यं बहुविधं प्रयाणाय परेषुतुः गणेश्वराश्च सन्नद्याः नानावाहनभूषणाः प्रणवाकारमाद्यन्तं पञ्चमण्डलमण्डितम् अरुरोहरथं भद्रमम्बिकापीतरीश्वरः ससूनुगणमिन्द्राद्याः सर्वे अप्यनुयुः स्वराः चित्रध्वजप्य व्यजनचामरपुष्पवर्षसङ्गीतनृत्यविहैरपि वाद्यवर्गैः सम्मानितः पशुपतिः परया च देव्या शाकं तयोशमरभूमिगात्ससैन्यः समीक्ष्य तु तयोर्युद्धं निगूढोऽभ्रंशमास्थितः समाप्तवाद्यनिर्घोषः शान्तोरुगणानिश्वनः। अथ ब्रह्माच्युतो वीरो हन्तु कामो परस्परं
महेश्चरेण चास्त्रेण तथा पाशुपतेन च अस्त्रज्वालैरथो दग्धं ब्रह्मविष्णवोर्जगत्त्रयम् ईशोऽपि तं निरीक्ष्याथ यकालप्रलयं भृशं महानलस्तम्भविभीषणाकृतिर्भूव तन्मध्यतलेश निष्कलः ते अस्त्रे चापि सज्ज्वाले लोकसंहरणक्षमे निपेततुः क्षणेनैव ह्याविर्भूते महानले दृष्ट्वा तदद्भुतं चित्रमस्त्रशान्तिकरं शुभं किमेतत् तद्भुताकारमित्योचुश्च परस्परम् अतीन्द्रियमिदं स्तम्भमग्निरूपं किमुत्थित अस्योर्ध्वमपि चाधश्च आवयोर्लक्ष्यमेव हि इति व्यवस्थितो वीरो मिलितो वीरमानिनो तत्परो तत्परीक्षार्थं प्रतस्ताते अथ सत्वरम् आवयोर्मिश्रयोस्तत्र कार्यमेकं न सम्भवेत् इत्युक्ताशु करतनुर्विष्णुस्तस्यादिमीयवान् तथा ब्रह्मा हंसतनुस्तदन्तं वीक्षितुं ययौ भित्त्वा पातालनिलयं गत्वा दूरतरं हरिः नापश्यत्तस्य संस्थानं स्तम्भश्चानलवर्चसः शान्तः ससुकरहरिः प्राप पूर्वं रणाङ्गणम् अथ गच्छंस्तु व्योम्ना च विधिस्तात पिता तव ददर्शं केतकीपुष्पं द्विच्युतमद्भुतम् सौरभ्यमम्लानं बहुवर्षच्युतं तथा अन्वीक्ष्य च तयो कृत्यं भगवान् परमेश्वरः परिहासं तु कृतवान् कम्पनाचलितं शिरः तस्मात्तावन्नुगृह्णातुं च्युतं केतकमुत्तमम् किं त्वं पतसि पुष्पेश पुष्पराटकेन वैधतः आदिमस्याप्रमेयस्य स्तम्भमध्याच्युतश्चिरं न सम्पश्यामि तस्मात् त्वं जह्यास्यामन्तदर्शने अस्यान्तस्य च सेवार्थं हंसमूर्तिरिहागतः इतः परं सखे मे अद्य त्वया कर्तव्यमीप्सितं मया सह त्वया वाच्यमेतद्दिशोऽश्व सन्निधौ स्तम्भान्तो वीक्षितो धात्रा तत्र साक्ष्यहमच्युत इत्युक्ता केतकं तत्र प्रणनाम पुनः पुनः असत्यमपि सत्सस्तं स्यादापदित्यनुशासनं समीक्ष्य तत्राच्युतमायतश्रमं प्रनष्टहर्षं तु ननर्तहसीत् उवाच चैनं परमार्थच्युतं षड्धात्वादः सविधिस्ततो अच्युतं
स्तम्भाग्रमेतत्समुदीक्षितं हरे तत्रैव साक्षी ननु केतकं त्विदं ततो अवदत् दत्तत्र हि केतकं मृषा तथेति तद्धात्रवचस्तदन्तिके हरिष्य तत्सत्यमितीव चिन्तयन् इश्चकार तस्मै विधये नमः स्वयं षोडशैरूपचारैश्च पूजयामास तं विधिं प्रहर्तुं शठमग्निलिङ्गतः स ईश्वरस्तत्र बभूव साकृतिः समुत्थितः स्वामी विलोकनात् पुनः प्रकम्पपाणिः परिग्रह्य तत्पदम् आद्यन्तहीनवपुषि तैर्मोहबुद्ध्या भूयान् विमर्श इह नावति कामनोत्तः सतं प्रसीद करुणाकर कश्मलं नो मृष्टं क्षमस्व विहितं भवतेव केल्या ईश्वरुवाच वत्स प्रसन्नोऽस्मि हरे यतस्त्वमीशत्वमिच्छन्नपि सत्यवाक्यं ब्रूयास्ततस्ते भविता जनेषु साम्यं मया सत्कृतिरप्यलप्सि इतः परं ते पृथगात्मनश्च क्षेत्रप्रतिष्ठोत्सवपूर्वपूजनं च इति देवः पुरा प्रीतः सत्येन हरये वरं ददौ स्वसाम्यमत्यर्थं देवसंगे च पश्यति इति श्री शिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां मनलस्तम्भाविष्कारवर्णनं नाम सप्तमोऽध्यायः। अष्टमोऽध्यायः। नन्दिकेश्वर उवाच ससर्जाथ महादेवः पुरुषं कश्चिदद्भुतं भैरवाख्यं ध्रुवोर्मध्यात् ब्रह्मदर्पा जिघांसया स वै तदा तत्र पतिं प्रणम्य शिवमङ्गले किं कार्यं करवाण्यत्र शीघ्रमाज्ञापय प्रभो। शिवोवाच वत्स यो अयं विधिः साक्षात् जगतामाद्यैवतं नूनमर्चय खड्गेन तिग्मेन जवशा परं स वै गृहीत्वैककरेण केशं तत्पञ्चमं द्रप्तं सत्यभाषिणं चित्वा शिरोह्यस्य निहन्तुमुद्यतः प्रकम्पयन् खड्गमतिस्फुटं करैः पिता तवोत्सृष्टविभूषणाम्बर स्त्रगुत्तरीयामलकेशसंहति प्रवातरम्भेव लतेव चञ्चलः पपात वै भैरवपादपङ्कजे तावद्विधिं तात द्विद्रक्षुरच्युतः कृपालुरश्मत्पतिपादपल्लवं निषिच्य बाष्पैरवदत्कृताञ्जलि जलिर्यथा शिशुः स्वं पितरं कलाक्षरम् अच्युतुवाच तया प्रयत्नेन पुरा हि दत्तं यदस्य पञ्चाननमीशचिह्नं तस्माच्छमस्वाद्यमनुग्रहार्यं कुरु प्रसादं विधेह्यमुष्मै इत्यर्थितोऽप्यस्य
अच्युतेनेशस्तुष्टः सुरगणाङ्गणे निवर्तयामाश तदा भैरवं ब्रह्म दण्डतः अथाह देवः कितमं विधिं विगत कन्धरं ब्रह्मस्तमर्हणाकाङ्क्षी सठे सत्त्वं समास्थितः नातर्ते सत्कृतिर्लोके भूयात् स्थानोत्सवादिकं ब्रह्मोवाच स्वामिन् प्रसीदाद्य महाविभूते मन्ये वरं मे शिरसः प्रमोक्षं नमस्तुभ्यं भगवते वन्धवे विश्वयोनये सहिष्णवे च दोषाणां शम्भवे शैलधन्वने ईश्वरुवाच अराजभयमेतद्वै जगत्सर्वं नशिष्यति ततस्तं जहि दण्डार्हं वह लोकधुरं शिशो वरं ददामि ते तत्र गृहाण दुर्लभं परं वैतानिकेषु ग्रहेषु यज्ञेषु च भवान् गुरु निष्फलस्त्वद्रते यज्ञः साङ्गश्च सह दक्षिणः अथाह देवः कितवं केतकं कूटसाक्षिणं रे केतकदुष्टस्तं शठदूरिमितो व्रज ममापि प्रेम ते पुष्पे मा भूत् पूजाश्रितः परम् इत्युक्ते तत्र देवेन केतकं देवजातया सर्वा निवारयामासुस्तत्पार्श्वादन्यतस्तदा केतकुवाच नमस्ते नाथ मे जन्म निष्फलं भवदाज्ञया सफलं क्रियतां तात क्षम्यतां मम किल्बिषं ज्ञानाज्ञानकृतं पापं नाशयत्येव ते स्मृतिः तादृशे त्वयि दृष्टे मे मिथ्यादोषः कुतो भवेत् तथा स्तुतस्तु भगवान् केतकेन सभास्थले न मे तदुद्धारणं योग्यं सत्यवागः मीश्वरः मदीयस्त्वां धीर्यष्यन्ति जन्म ते सफलं तथा त्वं वै वितानव्याजेन ममोपरि भविष्यसि इत्यनुगृह्य भगवान् केतकं विधिमाधवौ वीरराजसभामध्ये सर्वदेवैरभिष्टुतः इति श्रीशिवमहापुराणे प्रथमायां विद्वेषसंहितायां शिवानुग्रहवर्णनं नाम अष्टमोऽध्यायः। नवमोऽध्यायः। अथ नवमोऽध्यायः। नन्दिकेश्वरुवाच तत्रान्तरे तौ चप्नातं प्रणम्य विधिमाधवौ बद्धाञ्जलिपुटौ तूष्णीं तस्थतुर्दक्षवामगौ तत्र संस्थाय तौ देवं सकुटुम्बवरासने पूजयामासतुः पूज्यं पुण्यै पुरुषवस्तुभिः पौरुषं प्राकृतं वस्तु गेयं दीर्घाल्पकालिकम् हारनूपुरकेयूरकिरीटमणिकुण्डलैः यज्ञसूत्रोत्तरीयस्त्रक्षौममाल्याङ्गुलीयकैः पुष्पताम्बूलकर्पूरचन्दनागुरुलेपनैः धूपदीपसितच्छत्रव्यजनैः
व्यजनध्वजचामरैः अन्यैर्दिव्योपहारैश्च वाङ्मनोतीति वैभवै पतियोग्यै पश्चलभ्यैस्तौ समर्चयतां पतिं यदृच्छिष्टतमं वस्तु पतियोग्यं हि तद्ध्वजः तदस्त्वखिलमीशोऽपि पारम्पर्यचिकीर्षया सभ्यानां प्रददौ हृष्टं तर्थक तत्र यथाक्रमं कोलाहलो महानासीत्तत्र तदस्तु गुह्यतां तत्रैव ब्रह्मविष्णुभ्यां चर्चितः शङ्करः प्रसन्नः प्राहतौ नम्रो सस्मितं भक्तिवर्धनः ईश्वरुवाच तुष्टोऽहमद्य वां वत्सौ पूजयस्मिन् महादिने दिनमेतत्ततः पुण्यं भविष्यति महत्तरं शिवरात्रिरतिर्ख्याता तिथिरेषा मम प्रिया एतत्काले तु यः कुर्यात् पूजा मल्लिङ्गवेरयो कुर्यात् स जगतः कृत्यं स्थितिसर्गादिकं पुमान् शिवरात्रावहोरात्रं निराहारो जितेन्द्रिया अर्चयेत्वा यथा न्यायं यथा बलमवञ्चकः यत्फलं मम पूजायां वर्षमेकं निरन्तरं तत्फलं लभते सद्यः शिवरात्रौ मदर्चनात् मद्धर्म वृद्धिकालो अयं चन्द्रकाल इवाम्बुधे प्रतिष्ठाद्युत्सवो यत्र मामको मङ्गलायनः यत्पुनः स्तम्भरूपेण स्वाविरासमहं पुरा सकालो मार्गशीर्षे तु ऋक्ष्यमर्भकौ आर्द्रायां मार्गशीर्षे तु यः पश्येन्मामुखासखं मद्वेरेमपि वालिङ्गं स गुह्यादपि मे प्रियः अलं दर्शनमात्रेण फलं तस्मिन् दिने शुभे अभ्यर्चनं चेदधिकं फलं वाचामगोचरं रणरङ्गतले अमुष्मिन् यदहं लिङ्गवर्ष्मणा जम्भितो लिङ्गवतस्मल्लिङ्गस्थानमिदं भवेत् अनाद्यन्तमिदं स्तम्भमणु मात्रं भविष्यति दर्शनात्रं हि जगतां पूजनार्थं हि पुत्रकौ भोगावहमिदं लिङ्गं भुक्तिमुक्तेकसाधनं दर्शनस्पर्शनं ध्यानाज्जन्तूनां जन्ममोचनम् अनलाचलसङ्काशं यदिदं लिङ्गमुत्थितम् अरुणाचलमित्येव तदिदं ख्यातिमेष्यति अत्र तीर्थं च बहुधा भविष्यामि महत्तरं मुक्तिरप्यत्र जन्तूनां वासेन मरणेन च रथोत्सवादिकल्याणं जनावासं तु सर्वतः अत्र दत्तं हुतं जप्तं सर्वं कोटिगुणं भवेत् मच्छेत्रादपि सर्वस्माच्छेत्रमे तन्महत्तरम् अत्र संस्मृतिमात्रेण मुक्तिर्भवति देहिनां
तस्मान् महत्तरमिदं क्षेत्रमत्यन्तशोभनं सर्वकल्याणसम्पूर्णं सर्वमुक्तिकरं शुभम् अर्चयित्वात्र मामेव लिङ्गे लिङ्गिनमीश्वरं सालोक्यं चैव सामीप्यं सारूप्यं सार्चिरेव च सायुज्यमिति पञ्चते क्रियादीनां फलं मतं सर्वे अपि यूयं सकलं प्राप्स्यथाशु मनोरथं नन्दिकेशरुवाच इत्यनुग्रहे भगवान् विनीतो विधिमाधवौ यत्पूर्वं प्रहतं युद्धे तयोः सैन्यं परस्परं तदुत्थाप यदत्यर्थं स्वशक्त्या मृतधारया तयोर्मौढ्यं च वैरं च व्यपनेतुमुवाच तौ सकलं निष्कलं चेति स्वरूपद्वयमस्ति मे नान्यस्य कस्यचित् चितस्मादन्ये सर्वोऽप्यनीश्वरः पुरस्तात् स्तम्भरूपेण पश्चाद्रूपेण चार्भकौ ब्रह्मत्वं निष्कलं प्रोक्तमीशत्वं शकलं तथा द्वयं ममैव संसिद्धं न बदन्यस्य कस्यचित् तस्मादीशत्वमन्येषां युवयोरपि न क्वचित् तद्ज्ञानेन वामृतमीशमानं महाद्भुतं तन्निराकर्तुमत्रैव मुत्थितोऽहं रणक्षितौ त्यजतं मनमात्मीयं मयीशे कुरुतं मतिं मत्प्रसादेन लोकेषु सर्वोऽप्यर्थः प्रकाशते गुरुक्तिर्व्यञ्जकं तत्र प्रमाणं वा पुनः पुनः ब्रह्मतत्त्वमिदं गूढं भवत्प्रीत्या भणाम्यहम् अहमेव परं ब्रह्म मत्स्वरूपं कलाकलं ब्रह्मत्वादीश्वरश्चाहं कृत्यं मे अनुग्रहादिकं ब्रह्मत्वाद् ब्रह्मणत्वाच्च ब्रह्माहं ब्रह्म केशवौ समत्वाद्वयापकत्वाच्च तथैवात्माहमर्भकौ अनात्मानः परे सर्वे जीवा एव न संशयः अनुग्रहाद्यं सर्गान्तं जगत्कृत्यं च पञ्चकम् ईशत्वादेव मे नित्यं न मदन्यस्य कस्यचित् आदौ ब्रह्मत्व बुद्ध्यर्थं निष्कलं लिङ्गमुत्थितं तस्माद् ज्ञातमीशत्वं व्यक्तं द्योतयितुं हिवं सकलोऽहमतो जातः साक्षादीशस्तु तत्क्षणात् सकलत्वमतो गेयमीशत्वं मयि सत्वरं यदिदं निष्कलं स्तम्भं मम ब्रह्मत्वबोधकं लिङ्गलक्षणयुक्त्वान्मम लिङ्गं भवेदिदं तदिदं नित्यमभ्यर्थं युवाभ्यामत्र पुत्रकौ मदात्मकमिदं नित्यं मम सान्निध्य कारणं महत्पूज्यमिदं नित्यं भेदलिङ्गिनो यत्र प्रतिष्ठितं येन मदीयं लिङ्गमीदृशं
तत्र प्रतिष्ठितः सोऽहं प्रतिष्ठितोऽपि वत्सकौ मत्साम्यमेकलिङ्गस्य स्थापने फलमीरितं द्वितीये स्थापिते लिङ्गे मदैक्यं फलमेव हि लिङ्गं प्राधान्यतः स्थाप्यं तथा वीरं तु गौडकं लिङ्गाभावेन तच्छित्रं सवेरमपि सर्वतः। इति श्रीशिवमहापुराणे प्रथमायां विद्वेश्वरसंहितायां शिवस्य महेश्वराभिधानवर्णनं नाम नवमोऽध्यायः। अथ दशमोऽध्यायः। ब्रह्मा विष्णु ऊचुतुः सर्गादि पञ्चकृत्यस्य लक्षणं ब्रूहि नो प्रभो। शिवोवाच मत्कृत्यबोधनं गुह्यं कृपया प्रब्रवीमि वां सृष्टिः स्थितिस्तश्च संहारस्तिरोभावोऽप्यनुग्रहः पञ्चैव मे जगत्कृत्यं नित्यसिद्धं चाच्युतौ सर्गाः संरम्भस्तत्प्रतिष्ठिता स्थितिर्मता संहारो मर्दनं तस्य तिरोभावस्तदुत्क्रमः तन्मोक्षो अनुग्रहस्तन्मे कृत्यमेवं हि पञ्चकं कृत्यमेतद्हत्यन्यस्तूष्णीं गोपुरबिम्बवत् सर्गादि यच्चतुः कृत्यं संसारपरिजम्भ्रणं पञ्चममुक्तिहेतुर्वे नित्यं मयि च सुस्थिरं तदिदं पञ्चभूतेषु दृश्यते मामकैर्जनैः सृष्टिर्भूमौ स्थितिस्तो ये संहारः पावके तथा तिरोभावो अनिले तदनुग्रह इहाम्बरे सृज्यते धरया सर्वमद्भिः सर्वं प्रवर्धते अर्ध्यते तेजसा सर्वं वायुना चापनीयते व्योम्नानुगृह्यते सर्वं ज्ञेयमेवं हि सूरिभिः पञ्चकृत्यमिदं वोढुं ममास्ति मुखपञ्चकं चतुर्दिक्षु चतुर्वक्त्रं तन्मध्ये पञ्चमं मुखं युवाभ्यां तपसा लब्धमेतत्कृत्यद्वयं श्रुतौ सृष्टिस्थित्यभिदं भाग्यं मत्तः प्रीतादतिप्रियं तथा रुद्रमहेशाभ्यामन्यकृत्य द्वयं परम् अनुग्रहाख्यं केनापि लब्धुं नैव हि शक्यते तत्सर्वं पौविकं कर्म युवाभ्यां कालविस्मृतं न तद्रुद्रमहेशाभ्यां विस्मृतं कर्म तादृशं रूपे वेशे च कृत्ये च वाहने चासने तथा आयुधादौ च मत्साम्यमस्माभिस्तत्कृते कृतं मध्याह्नविरहाद्वत्सौ मौढ्यं वामेवमागतं मज्ज्ञाने सतिमैवं स्यान्मानं रूपं महेशवत् तस्मान् मज्ज्ञानसिद्ध्यर्थं मन्त्रोऽङ्कारनामकम् इतः परं प्रजपतं मामकं मानभञ्जनं
उपादिशं निजं मन्त्रोऽङ्कारो गुरुमङ्गलम् ओङ्कारो मन्मुखाज्जज्ञे प्रथमं मत्प्रबोधकः वाचको अयमहं वाच्यो मन्त्रो अयं हि मदात्मकः तदनुस्मरणं नित्यं ममानुस्मरणं भवेत् अकार उत्तरात् पूर्वमुकारः पश्चिमाननात् मकारो दक्षिणमुखात् बिन्दुः प्राङ्मुखतस्तदा नादो मध्यमुखादेवं पञ्चधासो विजृम्भितः एकीभूतः पुनस्तदो मित्येकाक्षरो अभवत् नामरूपात्मकं सर्वं वेदभूतकुलद्वयं व्याप्तमेतेन मन्त्रेण शिवशक्त्योश्च बोधक अस्मात् पञ्चाक्षरं यज्ञे बोधकं सकलस्य तत् अकारादिक्रमेणैव नकारादि यथाक्रमम् अस्मात् पञ्चाक्षरात् जाता मातृका पञ्चभेदता तस्माच्चिरश्चतुर्वक्त्रा त्रिपादां गायत्रीरेव हि वेदः सर्वस्ततो यज्ञे ततो वै मन्त्रकूटयः तन्मन्त्रेण तत्सिद्धिः सर्वसिद्धिरितो भवेत् अनेन मन्त्रकन्देन भोगो मोक्षस्य सिद्ध्यति सकला मन्त्रराजानः साक्षात् भोगप्रदाशु वा नन्दिकेशरुवाच पुनस्तयोस्तस्त्रतिरः पटं गुरुः प्रकल्प्य मन्त्रं च समादिशत् परं निधाय तक्षीर्थं कराम्बुजं शनैः रुद्रन्मुखं संस्थितयो सहाम्बिकः त्रिरुच्यार्याग्रहीन्मन्त्रं यन्त्रतन्त्रोक्तिपूर्वकं शिष्यो च ततो दक्षिणायामात्मानं च समर्पयत् प्रबुद्धहस्तौ किल तौ तदन्तिके तमु चतुर्देव वरं जगद्गुरुं ब्रह्माच्युतावूचतुः नमो निष्कलरूपाय नमो निष्कलतेजसे नमः सकलनाथाय नमस्ते सकलात्मने नमः प्रणववाच्याय नमः प्रणवलिङ्गने नमः सृष्ट्यादिकर्ते च नमः पञ्चमुखाय ते पञ्चब्रह्मस्वरूपाय पञ्चकृत्याय ते नमः आत्मने ब्रह्मणे तुभ्यमनन्तगुणशक्तये सकलाकलरूपाय शम्भवे गुरुवे नमः इति स्तुत्वा गुरुं पद्यैर्ब्रह्मा विष्णुश्च नेमतुः ईश्वरुवाच वत्सकौ सर्वतत्त्वं च कथितं दर्शितं च वां जपतं प्रणवं मन्त्रं देवादिष्टं मदात्मकं ज्ञानं च सुस्थिरं भाग्यं सर्वं भवति शाश्वतम् आर्द्यायां च चतुर्दश्यां तज्जप्यं त्वक्षयं भवेत् सूर्यगत्या महार्द्रायामेकं कोटिगुणं भवेत् मृगशीर्षान्तिमो भागः पुनर्वस्वादिमस्तथा आर्द्राश्रमं सदा गेयं पूजा होमादि तर्पणे दर्शनं तु प्रभाते च प्रातः संगव कालयोः
चतुर्दशी तथा ग्राह्या निशीथव्यापिनी भवेत् प्रदोषव्यापिनी चैव परयुक्ता प्रशस्यते लिंगं वेर च मे तुल्यं यजतां लिंगमुत्तमम् तस्माल्लिंगं परं पूज्यं वेरादपि मुमुक्षुभिः लिंगोंकारमन्त्रेण वेरं पञ्चाक्षरेण तु स्वयमेव हि शतद्रव्यैः प्रतिष्ठाप्यं परैरपि पूजयेदुपचारैश्च मत्पदं सुलभं भवेत् इति शास्ये तथा शिष्यो तत्रैवान्तर्हितः शिवः। इति श्रीशिवमहापुराणे प्रथमायां विद्वेश्वरसंहितायाम् ओंकारोपदेशवर्णनं नाम दशमोऽध्यायः। अथैकादशोऽध्यायः। ऋषय ऊचुः कथं लिंगं प्रतिष्ठाप्यं कथं वा तस्य लक्षणं कथं वा तत्समभ्यर्च्यं कथं देशे काले च केन हि। सूत उवाच युष्मदर्थं प्रवक्ष्यामि बुध्यतामवधानतः अनुकूले शुभे काले पुण्ये तीर्थे तटे तथा यथेष्टं लिंगमारोप्यं यत्र स्यान्नित्यमर्चनं पार्थिवेन तथाप्येन तैजसेन यथा रुचि कल्पलक्षणसंयुक्तं लिंगपूजाफलं लभेत् सर्वलक्षणसंयुक्तं सत्यः पूजाफलप्रदं चरे विशिष्यते सूक्ष्मं स्थावरे स्थूलमेव हि सलक्षणं सपीठं च स्थापयेच्छिवनिर्मितं मण्डलं चतुरस्रं वा त्रिकोणमथवा तथा कट्वाङ्गवन्मध्यसूक्ष्मं लिंगपीठं महाफलं प्रथमं मृच्छिलादिभ्यो लिंगं लोहादिभिः कृतं येन लिंगं तेन पीठं स्थावरे हि विशिष्यते लिंगं पीठं चरेत्वेकं लिंगं बाणकृतं विना लिंगप्रमाणं कर्तॄणां द्वादशाङ्गुलमुत्तमं न्यूनं चेत् फलमल्पं स्यादधिकं नैव दुष्यते कर्तुरेकाङ्गुलन्यूनं चरैरपि च तथैव हि आदौ विमानं शिल्पेन कार्यं देवगणैर्युतं तत्र गर्भगृहे रम्ये दृढे दर्पणसन्निभे भूषिते नवरत्नैश्च दिग्द्वारे च प्रधानके नीलं रक्तं च वैढूर्यं श्यामं वार कथं तथा मुक्ता प्रवालगो मेदवज्राणि नवरत्नकं मध्ये लिंगं महद्द्रव्यं निक्षिपेत् सह वैदिके सम्पूज्य लिंगशत्यादै पञ्चमस्थाने यथाक्रमम् अग्नौ च हुत्वा बहुधा हविषा शकुलं च माम् अभ्यर्च्य गुरुमाचार्यमतैः कामैश्च बान्धवं दद्यादैश्वर्यमर्थिभ्यो जडमप्यजडं तथा स्थावरं जङ्गमं जीवं सर्वं सन्तोष्य यत्नतः सुवर्णपूरिते शुभ्रे नवरत्नैश्च पूरिते
सत्यादिब्रह्मचोच्चार्य ध्यात्वा देवं परं शुभम् उदीर्य च उदीर्य च महामन्त्रोंकारं नादघोषितं लिंगं तत्र प्रतिष्ठाप्य लिंगं पीठेन योजयेत् लिंगं सपीठं निक्षिप्य नित्यलेपेन बन्धयेत् एवं वेरं च संस्थाप्यं तत्रैव परमं शुभं पञ्चाक्षरेण वीरं तु उत्सवार्थं बहिस्तथा वीरं गुरुभ्यो गृहीत्यात् साधुभिः पूजितं तु वा एवं लिंगे च वीरे च पूजा शिवपदप्रदा पुनश्च द्विविधं प्रोक्तं स्थावरं जङ्गमं तथा स्थावरं लिङ्गमित्याहुस्तरुगुल्मादिकं तथा जङ्गमं लिङ्गमित्याहुः कीटादिकं तथा जङ्गमं लिङ्गमित्याहुः क्रमिकीटादिकं तथा स्थावरस्य च शुश्रूषा जङ्गमस्य च तर्पणं तत्तत्सुखानुरागेण शिवपूजां विदुर्बुधा पीठमम्बामयं सर्वं शिवलिङ्गं च चिन्मयं यथा देवी मुमामङ्के धृत्वा तिष्ठति शङ्करः तथा लिङ्गमिदं पीठं धृत्वा तिष्ठति सन्ततम् एवं स्थाप्य महालिङ्गं पूजयेदुपचारकैः नित्यपूजा यथाशक्ति ध्वजादिकरणं तथा इति संस्थापयेल्लिङ्गं साक्षात् शिवपदप्रदम् अथवा चरलिङ्गं तु षोडशैरुपचारकैः पूजयेच्च यथा न्यायं क्रमात् शिवपदप्रदम् आवाहनं चासनं च अर्घ्यं पाद्यं तथैव च तदङ्गाचमनं चैव स्नानमभ्यङ्गपूर्वकं वस्त्रं गन्धं च पुष्पं दीपं धूपं निवेदनं नीराजनं च ताम्बूलं नमस्कारो विसर्जनम् अथवार्घ्यादिकं कृत्वा नैवेद्यान्तं यथाविधि अथाभिषेकं नैवेद्यं नमस्कारं च तर्पणं यथाशक्ति सदा कुर्यात् क्रमात् शिवपदप्रदम् अथवा मानुषे लिङ्गे अप्यार्षे दैवे स्वयंभुवि स्थापिते अपूर्वके लिङ्गेशोपचारं यथा तथा पूजोपकरणे दत्ते यत्किञ्चित् फलमश्नुते प्रदक्षिणा नमस्कारैः क्रमाच्चिव पदप्रदं लिङ्गदर्शनमात्रं वा नियमेन शिवप्रदं मृत्पिष्टघोषकत्पुष्पैः करवीरेण वा फलैः गुडेन नवनीतेन भस्म नान्यैर्यथा रुचि लिङ्गं यत्नेन कृत्वान्ते यजेत् तदनुसारतः अङ्गुष्ठादावपि तथा पूजामिच्छन्ति केचन लिङ्गकर्मणि सर्वत्र निषेधो अस्ति न कर्हिचित् सर्वत्र फलदाता हि प्रयासानुगुणं शिवः अथवा लिङ्गदानं वा लिङ्गमौल्य
मथापि वा श्रद्धया शिवभक्त्या यदत्तं शिवपदप्रदम् अथवा प्रणवं नित्यं जपेत सहस्रकं सन्ध्योश्च सहस्रं वा गेयं शिवपदप्रदम् जपकाले मकारान्तं मनः शुद्धिकरं भवेत् समाधौ मानसं प्रोक्तुम् उपांशु सार्वकालिकं समानप्रणमं चेमं बिन्दुनादयुतं विदुः अथ पञ्चाक्षरं नित्यं जपेदयुतमादरात् सन्ध्योश्च सहस्रं वा गेयं शिवपदप्रदं प्रणवेनादिसंयुक्तं ब्राह्मणानां विशिष्यते दीक्षायुक्तं गुरुर्ग्राह्यं मन्त्रमायात फलाप्तये कुम्भस्नानं मन्त्रदीक्षां मातृकान्यासमेव च ब्राह्मणः सत्यपूतात्मा गुरुर्ज्ञानी विशिष्यते द्विजानां च नमः पूर्वमन्येषां च नमो अन्तकं स्त्रीणां च केचिदिच्छन्ति नमो अन्तं च यथाविधि विप्रस्त्रीणां नमः पूर्वमिदमिच्छन्ति केचन पञ्चकोटिजपं कृत्वा सदाशिवसमो भवेत् एतद्वित्रिचतुःकोटया ब्रह्मादीनां पदं व्रजेत् जपेदक्षरलक्षं वा अक्षराणां पृथक् पृथक् अथवाक्षरलक्षं वा गेयं शिवपदप्रदं सहस्रं तु सहस्राणां सहस्रेण दिनेन हि जपेन्मन्त्रादिष्टसिद्धिर्नित्यं ब्राह्मणभोजनात् अष्टोत्तरसहस्रं वै गायत्रीं प्रातरेव हि ब्राह्मणस्तु जपेन्नित्यं क्रमात् शिवपदप्रदां वेदमन्त्रांश्च सूक्तानि जपेन् नियमास्थितः एकं दशार्णमन्त्रं च शतोनं च तदूर्ध्वकम् अयुतं च सहस्रं च शतमेकं विना भवेत् वेदपारायणं चैव गेयं शिवपदप्रदम् अन्यान् बहुतरान् मन्त्रान् जपेदक्षरलक्षतः एकाक्षरांस्तथा मन्त्रान् जपेदक्षरकोटितः ततः परं जपेच्चैव सहस्रं भक्तिपूर्वकम् एवं कुर्याद्याशक्तिक्रमाच्चिवपदं लभेत् नित्यं रुचिकरं त्वेकं मन्त्रमामरणान्तिकं सहस्रमोमिति जपेत् सर्वाभीष्टं शिवाज्ञया पुष्पारामादिकं व्यापि तथा सम्मार्जनादिकं शिवाय शिवकार्यार्थे कृत्वा शिवपदं लभेत् शिवक्षेत्रे तथा वासं नित्यं कुर्याच्च भक्तितः जडानां च सर्वेषां मुक्तिदम् तस्मात् ध्वंसं शिवक्षेत्रे कुर्यात् मरणं बुधः लिङ्गास्तस्ततं पुण्यं क्षेत्रे मानुषके विदुः सहस्रारन्तिमात्रं तु पुण्यं क्षेत्रे तथार्षके दैवलिङ्गे तथा गेयं सहस्रारत्रिमानतः धनुष्प्रमाणसाहस्रं पुण्यं क्षेत्रे स्वयंभुवि पुण्यक्षेत्रे स्थिता वापि कूपाद्यं पुष्कराणि च शिवगङ्गेति विज्ञेयं शिवस्य वचनं तथा तत्र स्नात्वा तथा दत्त्वा जपित्वा हि शिवं व्रजेत्
शिवक्षेत्रं समाश्रित्य वसेदामरणं तथा द्वाहं दशाहं मत्स्यं वासपिण्डीकरणं तु वा आब्दिकं वा शिवक्षेत्रे क्षेत्रे पिण्डमथापि वा सर्वपापविनिर्मुक्तः सद्यः शिवपदं लभेत् अथवा सप्तरात्रं वा वसेत् वा पञ्चरात्रकं त्रिरात्रमेकरात्रं वा क्रमात् शिवपदं लभेत् स्ववर्णानुगुणं लोके स्वाचारात् प्राप्नुते नरः वर्णोद्धारेण भक्त्या च फलातिशयं नरः सर्वकृतं कामनया सद्यः फलमाप्नुयात् सर्वं कृतकामेन साक्षात् शिवपदप्रदं मध्याह्न सायाह्न महस्त्रिष्वेकतः क्रमात् प्रातर्विधिकरं गेयं मध्याह्नं कामिकं तथा सायाह्नं शान्तिक्यं गेयं रात्रावपि तथैव हि कालो निशीथो वै प्रोक्तो मध्ययामद्वयं निशि शिवपूजा विशेषेण तत्काले अभीष्टसिद्धिदा एवं ज्ञात्वा नरः कुर्वन्यथोक्तफलभाग् भवेत् कलौ युगे विशेषेण फलसिद्धिस्तु कर्मणा उक्तेन केनचिद्वापि यधिकारविभेदतः सद्वृत्तिः पापभीरुश्चेत्तत्फलमवाप्नुयात् ऋषय ऊचुः अथ क्षेत्राणि पुण्यानि समासात् कथ्यस्व नः सर्वाः स्त्रियश्च पुरुषा यान्याश्रित्य पदं लभेत् सूतयोगिवरश्रेष्ठ शिवक्षेत्रागमास्तथा श्रोतुवाच शृणोतु श्रद्धया सर्वक्षेत्राणि च तदागमान् इति श्री शिवमहापुराणे प्रथमायां विद्येश्वरसंहितायां शिवलिङ्गपूजादिवर्णनं नामैकादशोऽध्यायः। अथ द्वादशोऽध्यायः। सूतुवाच शृणुध्वमर्षयः प्राज्ञा शिवक्षेत्रं विमुक्तिदं तदागमांस्ततो वक्षे लोकरक्षार्थमेव हि पञ्चाशत्कोटिविस्तीर्णा सशैलवनकानना शिवाज्ञया हि पृथिवी लोकं धृत्वा च तिष्ठति तत्र तत्र शिवक्षेत्रं तत्र तत्र निवासिनां मोक्षार्थं कृपया देवः क्षेत्रं कल्पितवान् प्रभु परिग्रहात् ऋषीणां च देवानां च परिग्रहात् स्वयंभूतान्यथान्यानि लोकरक्षार्थमेव हि तीर्थे क्षेत्रे सदा कार्यं स्नानदानजपादिकम् अन्यथा रोगदारिद्र्यमूकत्वाद्याप्नुयान्नरः अथास्मिन् भारते वर्षे प्राप्नोति मरणं नरः स्वयंभूस्थानवासेन पुनर्मायुष्यमाप्नुयात् क्षेत्रे पापस्य करणं दृढं भवति भूषुरः पुण्यक्षेत्रे निवासे हि पापमन्वति नाचरेत् येन केनाप्युपायेन पुण्यक्षेत्रे वसेन्नरः सिन्धोः सतनदीतारे सन्ति क्षेत्राण्यनेकशः सरस्वती नदी पुण्या प्रोक्ता षष्टिमुखा तथा तत्तत्तीरे वसेत् प्राज्ञा क्रमात् ब्रह्मपदं लभेत् हिमवद्गिरिजा गंगा पुण्या शतमुखा नदी तत्तीरे चैव काश्यादि पुण्यक्षेत्राण्यके
क्षेत्राण्यनेकशः तत्र तीरं प्रशस्तं हि मृगबृहस्पतौ शोणभद्रो दशमुखः पुण्यो अभीष्टफलप्रदः तत्र स्नानोपवासेन पदं वैनायकं लभेत् चतुर्विंशमुखा पुण्या नर्मदा च महानदी तस्यां स्नानेन वासेन पदं वैष्णवमाप्नुयात् तमसा द्वादशमुखा रेवा दशमुखा नदी गोदावरी महापुण्या ब्रह्मगोवदनाशिनी एकविंशमुखा प्रोक्ता रुद्रलोकप्रदायिनी कृष्णावेणी पुण्यनदी सर्वपापक्षयावहा षष्ठादशमुखा प्रोक्ता विष्णुलोकप्रदायिनी तुङ्गभद्रा दशमुखा ब्रह्मलोकप्रदायिनी सुवर्णमुखरी पुण्या प्रोक्ता नवमुखा तथा तत्रैव सुप्रजायन्ते ब्रह्मलोकच्युतास्तथा सरस्वती च पम्पा च कन्या श्वेतनदी शुभा एतासां तीरवासेन इन्द्रलोकमवाप्नुयात् सह्याद्रिजा महापुण्या कावेरीति महानदी सप्तविंशमुखा प्रोक्ता सर्वाभीष्टप्रदायिनी तत्तीराः स्वर्गदाश्चैव ब्रह्मविष्णुपदप्रदा शिवलोकप्रदा शैवास्तथाभीष्टफलप्रदा नैमिषे बदरे स्नायान्मेषगे च गुरौरवौ ब्रह्मलोकप्रदं विद्यात्ततः पूजादिकं तथा सिन्धुनद्यां तथा स्नानं सिंहे कर्कटगेरवौ केदारोदकपानं च स्नानं च ज्ञानदं विदु गोदावर्यां सिंहमासे स्नायात् सिंह बृहस्पतौ शिवलोकप्रदमिति शिवेनोक्तं तथा पुरा यमुनाशोरयोः स्नायात् गुरो कन्यागतेरवौ धर्मलोके दन्तिलोके महाभोगप्रदं विदु कावेर्या च तथा स्नायात् तुलागेतुरवौ गुरौ विष्णोर्वचनमाहात्म्यात् सर्वाभीष्टप्रदं विदु वृश्चिके मासि सम्प्राप्ते तथार्के गुरुवृश्चिके नर्मदायां नदी स्नानादिष्णुलोकमवाप्नुयात् सुवर्णमुखरी स्नानं चापगे च गुरौरवौ शिवलोकप्रदमिति ब्रह्मणो वचनं यथा मृगमासि तथा स्नायाज्जहनप्या मृगगे गुरौ शिवलोकप्रदमिति ब्रह्मणो वचनं यथा ब्रह्मविष्णवोः पदे भुक्त्वा तदन्ते ज्ञानमाप्नुयात् गङ्गायां माघमासे तु तथा कुम्भगतेरवौ श्राद्धं वा पिण्डदानं वा तिलोदकमथापि वा वंशद्वयपितॄणां च कुलकूटयुद्धरं विदु कृष्णावेण्या प्रशंसन्ति मीनगे च गुरौरवो दत्ततीर्थे च तन्मसि स्नानमिन्द्रपदप्रदं गङ्गा वा सहयजां वा पापि समाश्रित्य वसेद्बुधः तत्कालकृतपापस्य क्षयो भवति निश्चितं रुद्रलोकप्रदान्येन सन्ति क्षेत्राण्यनेकशः ताम्रपत्री वेगवती ब्रह्मलोकफलप्रदे तयोस्तीरे हि सन्तेव क्षेत्राणि स्वर्गदानि च सन्ति क्षेत्राणि तन्मध्ये पुण्यदानि च भूरिशा तत्र वसन् प्राज्ञस्तादृशं च फलं लभेत् सदाचारेण सद्भृत्या सदा
भावनयापि च वसेत् दयालुः प्राज्ञो वै नान्यथा तत्फलं लभेत्। पुण्यक्षेत्रे कृतं पुण्यं बहुधा रिद्धिमृक्षति। पुण्यक्षेत्रे कृतं पापं महदन्वपि जायते। तत्कालं जीवनार्थश्चेत् चेत् पुण्येन च क्षयमेष्यति। पुण्यमैश्वर्यदं प्राहुः कायिकं वाचिकं तथा मानसं च तथा पापं तादृशं नाशयेद्विजा। मानसं व्रजलेपं तु कल्पकल्पानुगं तथा ध्यानादेव हि तन्नश्येन्नायथा नाशमृच्छति। वाचिकं जपजालेन कायिकं कायशोषणात् दानात् धनकृतं नश्येन्नान्यथा कल्पकोटिभिः। क्वचित् पापेन पुण्यं च वृद्धिपूर्वेण नश्यति। बीजांशश्चैव वृद्ध्यंशो भोगांशः पुण्यपापयोः। ज्ञाननाश्यो हि बीजांशो वृद्धिरुक्तप्रकारतः। भोगांशो भोगनाश्यस्तु नान्यथा पुण्यकोटिभिः। बीजप्ररोहे नष्टे तु शेषो भोगाय कल्पते। देवानां पूजया चैव ब्राह्मणानां च दानतः। तपोधिक्या च कालेन भोगः सह्यो भवेन्नृणां। तस्मात् पापमकृत्वैव वस्तव्यं सुखमिच्छता। इति श्री महापुराणे प्रथमायां विद्वेषसंहितायां शिवक्षेत्रवर्णनं नाम द्वादशोऽध्यायः। अथ त्रयोदशोऽध्यायः। ऋषयः ऊचुः सदाचारं श्रावयाशु येन लोकाज्जयेद्बुधः। धर्माधर्ममयान् ब्रूहि स्वर्गनारदांस्तथा। सूतुवाच सदाचारयुतो विद्वान् ब्राह्मणो नामतः। वेदाचारयुतो विप्रो येतेरेकैकवान् द्विजः। अल्पाचारो अल्पवेदश्च क्षत्रियो राजसेवकः। किञ्चिदाचारवान् वैश्यः कृषिवाणिज्यकृत्तथा। शूद्रब्राह्मण इत्युक्तः स्वयमेव हि कर्षकः। असूयालुः परद्रोही चाण्डालद्विज उच्यते। पृथिवीपालको राजा इतरे क्षत्रिया मताः। धान्यादिक्रयवान् वैश्य इतरो वणिगुच्यते। ब्रह्मक्षत्रियवैश्यानां शुश्रूषः शूद्र उच्यते। कर्षको वृषलो गेय इतरे चैव दस्यवः। सर्वो ह्युषः प्राङ्मुखस्य चिन्तयेत् देवपूर्वकान् धर्मानर्थाश्च तत्क्लेशानायं च व्ययमेव च। आयुर्द्वेषस्य मरणं पापं भाग्यं तथैव च। व्याधिः पुष्टिस्तथा शक्तिः प्रातरुत्थानदिक्फलं। निशान्त्ययामोषा गेया यामार्धं सन्धिरुच्यते। तत्काले तु समुत्थाय विन्मूत्रे विसृजेद्विजः। गृहात् दूरं ततो गत्वा बाह्यतः प्रावृतस्तथा। उदङ्मुखः समाविश्य प्रतिबन्धे अन्यादिङ्मुखः। जलाग्निब्राह्मणादीनां देवतां नाभिमुख्यतः। लिङ्गपिधाय वामेन मुखमन्नेन पाणिना। मलमुत्सृज्य चोत्थाय न पश्यश्चैव तन्मलम्। उद्धृतेन जलेनैव शौचं कुर्यात् जलाद् बहिः। अथवा
पितरसि तीर्थावतरणं वन सप्त वा पंच वा त्रीन् विगुदं संशोधयन्मृदा लिंगे कर्कोटमात्रं तु गुरुदे प्रसृतिरिष्यते तत उत्थाय पद्धस्तशौचं गण्डूषमष्टकम् एनकेन च पत्रेण काष्ठेन च जलात् बहिः कार्यं सन्तर्जनीं त्यज्य दन्तधावन मीरितं जलदेवान्नमस्कृत्य मन्त्रेण स्नानमाचरेत् अशक्तः कण्ठदग्नं वा कटिदग्नमथापि वा अजानुजलमाविश्य मन्त्रस्नानं समाचरेत् देवादींस्तर्पयेत् विद्वांस्तत्र तीर्थजलेन च धौतवस्त्रं समादाय पञ्चकक्षेन धारयेत् उत्तरीयं च किञ्चैव धार्यं सर्वेषु कर्मसु नद्यादितीर्थस्नाने तु स्नानवस्त्रं न शोधयेत् वापि कूपगृहादौ तु स्नानादूर्ध्वं नयेत् बुधः शिलादार्वादिके वापि जले वापि स्थलेऽपि वा संशोध्य पीडयेद्वस्त्रं पितॄणां तृप्तयेजुद्विजाः जावालकोक्तमन्त्रेण भस्मना च त्रिपुण्ड्रकम् अन्यथा चोज्जले पातस्ततो नरकमृच्छति आपो हिष्ठेति शिरसि प्रोक्षयेत् पापशान्तये यस्येति मन्त्रं पादे तु सन्धिप्रोक्षणमुच्यते हृदये मूर्धि पादे च मूर्धि हृत्पाद एव च हृत्पादमूर्धि सम्प्रोक्ष्य मन्त्रस्नानं विदुर्बुधा ईशत्स्पर्शे च द्वौ स्वास्थ्ये राजराष्ट्रभयेऽपि च अगत्यागतिकाले च मन्त्रस्नानं समाचरेत् प्रातः सूर्यानुवाकेन सायमग्न्युवाकतः अपः पीत्वा तथा मध्ये पुनः प्रोक्षणमाचरेत् गायत्र्या जपमन्त्रान्ते त्रिरूर्ध्वं प्राग् विनिक्षिपेत् मन्त्रेण सह चैकं वै मध्ये अर्घं तु रवेर्द्विजा अथ जाते च सायाह्वे भुवि पश्चिमदिङ्मुखः उद्धृत्य दद्यात् प्रातस्तु मध्ये अङ्गुलिभिस्तथा अङ्गुलीनां च रन्ध्रेण लम्बं पश्येद् दिवाकरम् आत्मप्रदक्षिणं कृत्वा चमनमाचरेत् सायं मुहूर्तादर्वाक्तु कृत्वा सन्ध्याव्रता भवेत् अकालात् काल इत्युक्तो दिने अतीते यथाक्रमे दिवातीते च गायत्री शतं नित्यं क्रमात् जपेत् आदशाहात् परातीतं गायत्रीं लक्षमभ्ययेत् मासातीते तु नित्ये हि पुनश्चोपयं चरेत् ईशा गौरी गुहो विष्णुर्ब्रह्मा चन्द्रश्च वै यमः एवं रूपांश्च वै देवांस्तर्पयत् यदर्थसिद्धये ब्रह्मार्पणं ततः कृत्वा शुद्धाचमनमाचरेत् तीर्थदक्षिणतः सस्ते मठे मन्त्रालये बुध तत्र देवालये वापि गृहे वा नियतस्थले सर्वान् देवान् नमस्कृत्य स्थिरबुद्धिस्थिरासनः प्रणवं पूर्वमभ्यस्य गायत्रीमभ्यसेत् ततः जीवब्रह्मैक्यविषयं बुद्ध्या प्रणवमभ्यसेत् त्रैलोक्यसृष्टिकर्तारं स्थितिकर्तारमच्युतम्
मुच्यतुं सह संहर्तारं च रुद्रं स्वप्रकाशमुपास्महे ज्ञानकर्मेन्द्रियाणां च मनोवृत्तिर्भिस्तथा भोगमोक्षप्रदे धर्मे ज्ञाने च प्रेरयेत् सदा इत्थमर्थं धिया ध्यायन् ब्रह्म प्राप्नोति निश्चयं केवलं वा जपेन्नित्यं ब्राह्मणस्य च पूर्तये सहस्रमभ्यसेन्नित्यं प्रातर्ब्राह्मणपुङ्गवः अन्येषां च यथाशक्ति मध्याह्ने च शतं जपेत् सायं द्विदशकं गेयं शिखाष्टकसमन्वितं मूलाधारं समारभ्य द्वादशांस्थितांस्तथा विद्वेष ब्रह्म विष्णवीश जीवात्मपरमेश्वरान् ब्रह्मबुद्ध्या तदैक्यं च सोऽहं भावनया जपेत् तानेव ब्रह्मरन्ध्रादौ कायाद् बाह्ये च भावेत् महत्तत्त्वं समारभ्य शरीरं तु सहस्रकम् एकैकस्मात् जपादेकमतिक्रम्य शनैः शनैः परस्मिन्योजयेज्जीवं जपतत्त्वमुदाहृतं शतद्विशकं देहं शिखाष्टकसमन्वितं मन्त्राणां जप एवं हि जपादिक्रमादिदुः सहस्रं ब्राह्मदं विद्याच्छत महेन्द्रप्रदं विदुः इतरत्वात्मरक्षार्थं ब्रह्मयोनिषु जायते दिवाकरमुपस्थाय नित्यमित्थं समाचरेत् लक्ष्यद्वादशयुक्तस्तु पूर्णब्राह्मण ईरितः गायत्र्या लक्ष्यहीनं तु वेदकार्येण योजयेत् आसप्ततेस्तु नियमं पश्चात् प्रवाजनं चरेत् प्रातर्द्वादशसहस्रं प्रव्राजी प्रणवं जपेत् दिने दिने त्वतिक्रान्ते नित्यमेव क्रमात् जपेत् मासादो क्रमशो अतीते सार्धलक्षजपेन हि अथ ऊर्ध्वमतिक्रान्ते पुनः प्रैषं समाचरेत् एवं कृत्वा दोषशान्तिरन्यथा रौरवं व्रजेत् धर्मार्थयोस्ततो यत्नं कुर्यात् कामी न चेत्तरः ब्रह्मणो मुक्तिकामः स्यात् ब्रह्मज्ञानं सदाभ्यसेत् धर्मादर्थो अथेतो भोगो भोगा वैराग्यसम्भवः धर्मार्जितार्थभोगेन वैराग्यमुपजायते विपरीतार्थभोगेन राग एव प्रजायते धर्मस्य द्विविधः प्रोक्तो द्रव्यदेहद्वयेन च द्रव्यमिज्यादिरूपं स्यात्तीर्थस्नानादिदैहिकं धर्मेण धनमाप्नोति तपसा दिव्यरूपतां निष्कामः शुद्धिमाप्नोति शुद्ध्या ज्ञानं न संशयः कृतादो हि तपः श्लाघ्यं द्रव्यधर्मः कलौ युगे कृते ध्यानज्ञानसिद्धिस्त्रेतायां तपसा तथा द्वापरे यजनाज्ञानं प्रतिमा पूजया कलौ यादृशं पुण्यपापं वा तादृशं फलमेव हि द्रव्यदेहाङ्गभेदेन न्यूनवृद्धिक्षयादिकम् अधर्मो हिंसिकारूपो धर्मस्तु सुखरूपकः अधर्मात् दुःखमाप्नोति धर्माद्वै सुखमेधते विद्यात् दुर्वृत्तितो दुःखं सुखं विद्यात् सुवृत्तितः धर्मार्जनमतः कुर्याद् भोगमोक्षप्रसिद्धये सकुटुम्बस्य विप्रस्य चतुर्जनस्य
चतुर्जनयुतस्य च शतवर्षस्य वृत्तिं तु दत्तात् दत्यात् तद्ब्रह्मलोकदं चन्द्रायणसहस्रं तु ब्रह्मलोकप्रदं विदुः सहस्रम्ब सहस्रस्य कुटुम्बस्य प्रतिष्ठां क्षत्रियश्चरेत् इन्द्रलोकप्रदं विद्यादयुतं ब्रह्मलोकदं यां देवतां पुरस्कृत्य दानमाचरेत् ते नरः तल्लोकमवाप्नोति इति वेदविदो विदुः। अर्थहीनः सदा कुर्यात्तप सामर्जनं तथा तीर्थाच्च तपसा प्राप्तं सुखमक्षयमश्नुते। अर्थार्जनमथो वक्षे न्यायतः सुसमाहितः कृतात् प्रतिग्रहाच्चैव याजनाच्च विशुद्धतः अदैन्यादनति क्लेशात् ब्राह्मणो धर्मार्जयेत् क्षत्रियो बाहुवीरेण कृषि गोरक्षणाद् विषः न्यायार्जितस्य वित्तस्य दानात् सिद्धं मनुष्यमश्नुते। ज्ञानसिद्ध्या मोक्षसिद्धिः सर्वेषां गर्वानुग्रहात् मोक्षात् स्वरूपसिद्धिः स्यात् परानन्दं समश्नुते। सत्संगात् सर्वमेतद्वै नराणां जायते द्विजा धनधान्यादिकं सर्वं देयं वै गृहमेधिना यदत्काले वस्तु जातं फलं वा धान्यमेव च तत्तत्सर्वं ब्राह्मणेभ्यो देयं वै हितमीक्षिता जलं चैव सदा देयमन्नं क्षुद्याधिशान्तये क्षेत्रधान्यं तथा मान्नमन्नमेवं चतुर्विधं यावत्कालं यदन्नं वै भुक्त्वा श्रवणमेधते तावत् कृतस्य पुण्यस्य त्वर्धं दातुर्न संशयः। गृहीता हि गृहीतस्य दानाद्वै तपसा तथा पापसंशोधनं कुर्यादन्यथा रौरवं व्रजेत्। आत्मवित्तं त्रिधा कुर्याद्धर्म वृद्ध्यात्मभोगतः नित्यनैमित्तिकं काम्यं कर्म कुर्याद्धर्मतः वित्तस्य वर्धनं कुर्यात् वृद्ध्यंशेन हि साधकः हितेन हितमेध्येन भोगांश सतश्चरेत् कृष्यर्जिते दशांशं हि देयं पापस्य दुर्दये शेषेण कुर्याद्धर्मादि अन्यथा रौरवं व्रजेत्। अथवा पापबुद्धिः स्याच्छयं वा सस्यमेष्यति वृद्धिवाणिज्यके देयं षडशं हि विचक्षणैः शुद्धपतिग्रहे देयं चतुर्थांशं द्विजोत्तमैः अकस्मादुत्थिते हर्थे हि देयमर्धं द्विजोत्तमैः असत्प्रतिग्रहे सर्वं दुर्दानं सागरक्षिपेत् आहूय दानं कर्तव्यमात्मभोगसमृद्धये पृष्ठं सर्वं सदा देयमात्म शक्त्यनुसारतः जन्मान्तरे ऋणीः स्यादत्ते पृष्ठवस्तूनि परेषां च तथा रोषं न प्रशंसे द्विचक्षणः विद्वेषेण तथा ब्रह्मन् श्रुतं दृष्टं च नो वदेत् न वदेत् सर्वजन्तूनां हृदि रोषकरं बुधा सन्धयोरग्निकार्यं च कुर्यादैश्वर्यसिद्धये अशक्तस्त्वेककाले वा सूर्याग्नि च यथाविधि तण्डुलं धान्यमाज्यं वा फलं कन्दं हविस्तथा स्थालीपाकं तथा कुर्याद्यथा न्यायं यथाविधि प्रधानहोममात्रं वा हव्याभावे समाचरेत्। नित्यसन्धानमित्युक्तं तं जस्त्रं विदुर्बुधा अथवा जपमात्रं वा सूर्यवन्दनमेव च एवमात्मार्थिनः
कुर्युर्थार्थी च यथा विधि ब्रह्मयज्ञरता नित्यं देवपूजा रतास्तथा अग्निपूजा परा नित्यं गुरुपूजा रतास्तथा ब्रह्मणानां तृप्तिकराः सर्वे स्वर्गस्य भागिनः इति श्रीशिवमहापुराणे प्रथमा विद्वेश्वरसंहितायां सदाचारवर्णनं नाम त्रयोदशोऽध्यायः।